नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 13तमः श्लोकः अहमत्र पठामि। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते त्वघं पापाः ये पचन्त्यात्मकारणात्। अतः श्लोकस्य पदच्छेदः। यज्ञशिष्टाचिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते तु अघं पापाः ये पचन्ति आत्मकारणात्। अतः श्लोकस्य अस्य अन्वयः। यज्ञशिष्टाचिनः सन्तः सर्वकिल्बिषैः मुच्यन्ते ये आत्मकारणात् पचन्ति ते पापाः तु अघं भुञ्जते। अनन्तरं श्लोकस्य अस्य सारांशश्च वैश्वदेवादियज्ञान् देवान् अर्पयित्वा तच्छेषं यज्ञजिष्टं भोक्तुकामाः सज्जनाः सर्वपापेषु मुक्ताः भवन्ति। किन्तु यः स्वार्थान् पजित्वा भुङ्क्ते सः स्वीयपापकर्माणि एव भुनक्ति च। धन्यवादः।